द्वितीयः पाठः मेघो वर्षति। વાદળ વરસે છે। मेघो वर्षति प्रवहति नीरम्। मेघो वर्षति प्रवहति नीरम्। तृष्यति कृषिकः गच्छति गोष्ठम्। तृष्यति कृषिकः गच्छति गोष्ठम्। नयति च वृषभम् अलमपि वहति। नयति च वृषभम् अलमपि वहति। कर्षति क्षेत्रं वपति च बीजम्। कर्षति क्षेत्रं वपति च बीजम्। रोहति सस्यं फलति प्रकामम्। रोहति सस्यं फलति प्रकामम्। भवति समृद्धि मनुकुलवृद्धि। भवति समृद्धि मनुकुलवृद्धि।